श्रीगोपालविंशतिः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। वन्दे बृन्दावनचरं वल्लवीजनवल्लभं जयन्ती सम्भवं धाम वैजयन्ती विभूषणम्। वन्दे बृन्दावनचरं वल्लवीजनवल्लभं जयन्ती सम्भवं धाम वैजयन्ती विभूषणम्। वाचं निजाङ्गरसिकां प्रसमीक्षमाणः वक्त्रारविन्दविनिवेशितपाञ्चजन्यः वर्णत्रिकोणरुचिरे वरपुण्डरीके बद्धासनो जयति वल्लभचक्रवर्ती। आम्नाय गन्धिरुचिरस्फुरिताधरोष्टम् आश्राविलेक्षणम् अनुक्षणमन्दहासं गोपालडिम्बवपुषं कुहनाजनन्याः प्राणस्तनन्दयमवैमि परं पुमांसम्। आविर्भवध्वनिभृथाभरणं पुरस्तात् आकुञ्चितैकचरणं निभृतान्यपादं दध्नानिमन्तमुकरेण निबद्धताळं नाथस्य नन्दभवने नवनीतनाट्यं। हर्तुं कुम्भे विनिहितकरस्वादु हैयङ्गवीणं दृष्ट्वा दामग्रहणचटुलां मातरं जातरोषां। पायादीशत् प्रचलितपदो नावगच्छन्नतिष्ठन् मिथ्यागोपः सपदि नयने मीलयन् विश्वगोप्ता। व्रजयोषिदपाङ्गवेदनीयं मधुराभाग्यमनन्यभोग्यमीडे वसुदेववधूस्तनन्दयं तत् किमपि ब्रह्मकिशोरभावदृश्यं। परिवर्तितकन्दरं भयेन स्मितपुल्लादर पल्लवं स्मरामि। विटपित्वनिरासकं कयोश्चित् विपुलोलूकलकर्षकं कुमारं निकटेषु निशामयामि नित्यं निगमान्तैरधुनापि मृग्यमाणं। यमलार्जुनदृष्टबालकेलिं यमुना साक्षिकयौवनं युवानं पदवीम् अदवीयसीं विमुक्तेः अटवीसम्पदम् अम्बुवाहयन्ती। अरुणाधरसाभिलाषवंशां करुणां कारणमानुषीं भजामि। अनिमेषनिषेवणीयमक्ष्णोः अजहद्यौवनम् आविरस्तु चित्ते। कलहायितकुन्तलं कलापैः करुणोन्मादकविभ्रमं महो मे। अनुयायि मनोज्ञवंशनाळैः अवतु स्पर्शितवल्लवी विमोहैः। अनगस्मितशीतलैरसौ माम् अनुकम्पासरिधम्बुजैरपाङ्गैः अदराहितचारुवंशनाळाः मकुटालम्बिमयूरपिञ्चमालाः हरिनीलशिलाविभङ्गनीलाः
प्रतिभाः सन्तु ममान्तिमप्रयाणे अखिलानवलोकयामि कालान् महिलाधीनभुजान्तरस्य योनः अभिलाषपदं व्रजाङ्गनानाम् अभिलाभक्रमधूरमाभिरूप्यं हृदि मुग्धशिखण्डमण्डनः लिखितः केन ममैष शिल्पिना मदनातुरवल्लवाङ्गना वदनाम्भोजदिवाकरो युवा महसे महिताय मौलिना विनतेनाञ्जलिम् अञ्जनत्विषे कलयामि विमुग्धवल्लवी वलयाभाषितमञ्जुवेणवे जयति ललितवृत्तिं शिक्षितो वल्लवीना शिथिलवलयसिञ्जा शीतलैर्हस्तताळैः अखिलभुवनरक्षा गोपवेशस्य विष्णोः अधरमणिसुधायाम् अंशवान् वंशनाळः चित्राकल्पश्रवसि कलयन् लाङ्गलीकर्णपूरम् बर्होत्तंसस्फुरितचिकुरो बन्धुजीवं ददानः गुञ्जाबद्धा मुरसि ललितां धारयन् हारयष्टिं गोपस्त्रीणां जयति कि तव कोऽपि कौमारहारी लीलायष्टिं करकिसलये दक्षिणेऽन्यस्य धन्याम् हंसे देव्याक्पुलकरुचिरे सन्निविष्टान्यबाहुः मेघश्यामो जयति ललितो मेखला दत्तवेणुः गुञ्जापीडस्फुरितचिकुरो गोपकन्या भुजङ्गः प्रत्यालीडस्थितिमधिगतां प्राप्तगाढाङ्गपाळिं पश्चादीशन्मिलितनयनां प्रेयसीं प्रेक्षमाणः वस्त्रायन्त्रप्रणिहितकरो भक्तजीवातुरौ यात् वारिक्रीडानिबिडवसनो वल्लवी वल्लभो नः वासो हृत्वा दिनकरसुधा सन्निधौ वल्लवीनां लीलास्मेरो जयति ललिताम् आस्थितः कुन्दशाखां सौव्रीडाभिस्तदनुवसने ताभिरभ्यर्त्यमाने कामी कश्चित् करकमलयोरञ्जलिं याचमानः वासो हृत्वा दिनकरसुता सन्निधौ वल्लवीनां लीलास्मेरो जयति ललिताम् आस्थितः कुन्दशाखां सौव्रीडाभिस्तदनुवसने ताभिरभ्यर्त्यमाने कामी कश्चित् करकमलयोरञ्जलिं याचमानः इत्यनन्यमनसा विनिर्मिता वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतः प्रियो इत्यनन्यमनसा विनिर्मिता वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतः प्रियो कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमते निगमान्तदेशिकाय नमः।